अथ षष्ठः सर्गः। स निकामम् विमानेषु विचरन् कामरूपधृक् विचचारकपिर्लङ्काम् लाघवेन समन्वितः आससाद च लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् प्राकारेणार्कवर्णेन भास्वरेणाभिसंवृतम् रक्षितम् राक्षसैर्भीमैः सिंहैरिव महद्वनम् समीक्षमाणो भवनम् चकाशे कपिकुञ्जरः रूप्यकोपहितैश्चित्रैस्तोरणैर्हेमभूषणैः विचित्राभिश्च कक्ष्याभिर्द्वारैश्च रुचिरैर्वृतम् गजास्थितैर्महामात्रैः शूरैश्च विगतश्रमैः उपस्थितमसंहार्यैर्हयैः स्यन्दनयायिभिः सिंहव्याघ्रतनुत्राणैर्दान्तकाञ्चनराजतीः घोषबद्भिर्विचित्रैश्च सदा विचरितम् रथैः बहुरत्नसमाकीर्णम् परार्ध्यासनभूषितम् महारथसमावापम् महारथमहासनम् दृश्यैश्च परमोदारैस्तैस्तैश्च मृगपक्षिभिः विविधैर्बहुसाहस्रैः परिपूर्णम् समन्ततः विनीतैरन्तपालैश्च रक्षोभिश्च सुरक्षितम् मुख्याभिश्च वरस्त्रीभिः परिपूर्णम् समम् ततः मुदितप्रमदारत्नम् राक्षसेन्द्रनिवेशनम् वराभरणसंह्रादैः समुद्रस्वननिस्वनम् तद्राजगुणसम्पन्नम् मुख्यैश्च वरचन्दनैः महाजनसमाकीर्णम् सिंहैरिव महद्वनम् भेरीमृदङ्गाभिरुतम् शङ्खघोषविनादितम् नित्यार्चितम् पर्वसुतम् पूजितम् राक्षसैः सदा समुद्रमिव गम्भीरम् समुद्रसमनिस्वनम् महात्मनो महद्वेश्म महारत्नपरिच्छदम् महारत्नसमाकीर्णम् ददर्श स महाकपिः विराजमानम् वपुषा गजाश्वरथसङ्कुलम् लङ्काभरणमित्येव सोमन्यत महाकपिः चचार हनुमांस्तत्र रावणस्य समीपतः गृहाद्गृहम् राक्षसानामुद्यानानि च सर्वशः वीक्षमाणोऽप्यसन्त्रस्तः प्रासादांश्च चचारसः अवप्लुत्य महावेगः प्रहस्तस्य निवेशनम् ततोऽन्यत्पुप्लुवेवेश्म महापार्श्वस्य वीर्यवान् अथ मेघप्रतीकाशम् कुम्भकर्णनिवेशनम् विभीषणस्य च तथा पुप्लुवे स महाकपिः महोदरस्य च तथा विरूपाक्षस्य चैव हि विद्युज्जिह्वस्य भवनम् विद्युन्मालेस्तथैव च वज्रदंष्ट्रस्य च तथा पुप्लुवे स महाकपिः शुकस्य च महावेगः सारणस्य च धीमतः तथा चेन्द्रजितो वेश्म जगामहरियूथपः जम्बुमालेः सुमालेश्च जगामहरिसत्तमः रश्मिकेतोश्च भवनम् सूर्यशत्रोस्तथैव च वज्रकायस्य च तथा पुप्लुवे स महाकपिः धूम्राक्षस्याथ सम्पातेर्भवनम् मारुतात्मजः विद्युद्रूपस्य भीमस्य घनस्य विघनस्य च शुकनाभस्य चक्रस्य शठस्य कपटस्य च ह्रस्वकर्णस्य दंष्ट्रस्य लोमशस्य च रक्षसः युद्धोन्मत्तस्य मत्तस्य ध्वजग्रीवस्य सादिनः विद्युज्जिह्वद्विजिह्वानाम् तथा हस्तिमुखस्य च कराळस्य पिशाचस्य शोणिताक्षस्य चैव हि प्लवमानः क्रमेणैव हनुमान् मारुतात्मजः तेषु तेषु महार्हेषु भवनेषु महायशाः तेषामृद्धिमतामृद्ध्यम् ददर्श स महाकपिः सर्वेषाम् समतिक्रम्य भवनानि समम् ततः आससादाथ लक्ष्मीवान् राक्षसेन्द्रनिवेशनम् रावणस्योपशायिन्यो ददर्श हरिसत्तमः विचरन् हरिशार्दूलो राक्षसीर्विकृते क्षणाः शूलमुद्गरहस्तांश्च शक्तितोमरधारिणः ददर्श विविधान् गुल्मांस्तस्य रक्षः पतेर्गृहे राक्षसांश्च महाकायान् नानाप्रहरणोद्यतान् रक्तान् श्वेतान् सितांश्चापि हरींश्चापि महाजवान्
कुलीनान् रूपसम्पन्नान् गजान् परगजारुजान् शिक्षितान् गजशिक्षायामैरावतसमान् युधि निहन्तॄन् परसैन्यानाम् गृहे तस्मिन् ददर्श सः क्षरतश्च यथा मेघान् स्रवतश्च यथा गिरीन् मेघस्तनित निर्घोषान् दुर्धर्षान् समरे परैः सहस्रम् वाहिनीस्तत्र जाम्बूनदपरिष्कृताः हेमजालैरविच्छिन्नास्तरुणादित्यसन्निभाः ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने शिबिका विविधाकाराः सकपिर्मारुतात्मजः लतागृहाणि चित्राणि चित्रशालागृहाणि च क्रीडागृहाणि चान्यानि दारुपर्वतकानि च कामस्य गृहकम् रम्यम् दिवागृहकमेव च ददर्श राक्षसेन्द्रस्य रावणस्य निवेशने समन्दरसमप्रख्यम् मयूरस्थानसङ्कुलम् ध्वजयष्टिभिराकीर्णम् ददर्श भवनोत्तमम् अनन्तरत्ननिचयम् निधिजालम् समन्ततः धीरनिष्ठितकर्माङ्गम् गृहम् भूतपतेरिव अर्चिर्भिश्चापि रत्नानाम् तेजसा रावणस्य च विरराजत तद्वेश्मरश्मिवानिव रश्मिभिः जाम्बूनदमयान्येव शयनान्यासनानि च भाजनानि च शुभ्राणि ददर्श हरियूथपः मध्वासवकृतक्लेदम् मणिभाजनसङ्कुलम् मनोरममसम्बाधम् कुबेरभवनम् यथा नूपुराणाम् च घोषेण काञ्चीनाम् निःस्वनेन च मृदङ्गतलनिर्घोषैर्घोषवद्भिर्विनादितम् प्रासादसङ्घातयुतम् स्त्रीरत्नशतसङ्कुलम् सुव्यूढकक्ष्यम् हनुमान् प्रविवेश महागृहम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 6ठः सर्गः।